एकोनत्रिंशः सर्गः तथागतं तां व्यतितामनिन्दितां व्यतीतहर्षां परिदीनमानसां शुभां निमित्तानि शुभानि भेजिरे नरं श्रिया जुष्टमिवोपसेविनः तस्याशुभं वाममरालपक्ष्मं राज्यावृतं कृष्णविशालशुक्लं प्रास्पन्ददैकं नयनं सुकेश्या मीनाहतं पद्मनिवाभिताम्रं भुजश्च चार्वञ्चितवृत् तपीनः परार्घ्यकाला गुरुचन्दनार्हः अनुत्तमेनाद्युषितः प्रियेण चिरेण वाम समवेपताशु गजेन्द्रहस्तप्रतिमश्च पीन तयोर्दयो संहतयोस्तु जातः प्रस्पन्दमान पुनरुरुरस्या रामं पुरस्तात् स्थितमाचक्षे शुभं पुनर्हेम समानवर्णं ईषद्रज्योद्वस्तमिवातुलक्ष्याः वासस्थिताया शिखराग्रदन्त्याः किञ्चित् परिस्रंसत चारुगात्र्याः एतैर्निमित्तैरपरैश्च सुभ्रूः सञ्चोदिता प्रागपि साधुसिद्धैः वातातपक्लान्तमिव प्रणष्टं वर्षेण बीजं प्रतिसञ्जहर्ष तस्या पुनर्बिम्बफलोपमोष्टं स्वक्षिभ्रुकेशान्तमरालपक्ष्म वक्त्रं बभासे सितशुक्लदंष्ट्रम् राहोर्मुखाच्चन्द्र इव प्रमुक्तः सावीतशोकाव्यपनीततन्द्रा शान्तज्वराहर्ष विबुद्धसत्त्वा अशोभतार्या वदनेन शुक्ले शीतांशुनारात्रिरिवोदितेन इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे एकोनत्रिंशः सर्गः।